राम यो नित्यमच्युतपदाम्बुजयुग्मरुग्मा व्यामोगतश्रीधराणि तृणाय मे विभूतिः सर्वं यदेव नियमेन मदन्वयानामाद्यस्तनकुलपतेर्वकुलाभिरामम् श्रीमत्तदङ्ग्रीवलं प्रणमामि मूर्धनाभूतं सरस्य महदाप्रियभट्टनाद श्रीभक्तिसारकुलशेखर योगिवाहान् भक्ताङ्ग्रेणुपरहार यतीन्द्रमिश्रा श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यं श्रीवत्सयन्नमश्रेभ्यो मम भुक्तिमधीमहे दुप्तय श्रीकण्ठे यान्ति मङ्गलसूत्रदां रामानुवदच्छाया गोविन्द श्रेयसे मेस्तु भूयसे श्रीवेदव्यासभट्टार्यं श्रीरङ्गस्थलवासिनं श्रीवत्सयन्न सत्पुत्रं वन्दे श्रीरामदेशिकं श्रीवत्सयन्न कलसामुदिपूर्णचन्द्रं श्रीरङ्गराजपदलङ्गजिकिङ्कराग्र्यमधिराजगुरुभासरोजकं सन् श्रीरङ्गनाथगुरुवर्यमहं प्रपद्ये हारीतरङ्गसूनं वात्सल्यादिगुणोज्ज्वलं लक्ष्मीनरसिंहभट्टार्यं वन्देहं सज्जनाश्रियम् ओम श्री गोविंद गोविंद अस्य श्री शुक्लां भरधरं विष्णुं श्रीवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये शुक्रभद्राद्याः वारडद्याः प्रसदं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये ओम श्री गोविंद गोविंद अस्य श्री भगवतः महापुरुषस्य विश्वराज्ञा प्रवर्तमानस्य आद्यब्रह्मणः द्वितीयपरात्वे श्री शतवराकल्पे वैवस्वन्मुद्रे अष्टाविंशति प्रथमे पादे पद्वीवे वारणवर्णे पृथक्खण्डे नेरोः दक्षिणे वात्वे दहात्वे अस्मिन् वर्तमाने विभादिये प्रभवादियां तदुपरि रेवती नक्षत्रयुक्तायां भानुवासरयुक्तायाम् अस्याम् अस्य देवदेवस्य वासुदेवस्वरूपी रङ्गनाथस्य तत्त्वस्य क्रियमाण सम्पशुद्ध्यर्थं सर्व उपकरणशुद्ध्यर्थं स्वस्ति पुण्याः वाचनं करिष्ये। उदामृतत्वस्येषानः यतन्नेनातिरोहति एतावानस्य महिमा अधोऽध्यायाकृश्य पूर्णः भादोऽस्य विश्वाभूतानि विवादस्यामृतं दिवि त्रिवादोत्तमदयत्पुरुषः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् ॐ परोसे सामातो मा प्राप्त अहमन्तरिवप्पे मायदः प्रियोस्य धीमहि मंगलानि नामानि प्रियञ्च ते मनुष्याः यस्मायो मे त्वब्दः एतद्भक्तानादन्मे दास्या भवान् श्रेष्ठं मङ्गलं सर्वविद्युक्तो योगः सर्वविद्युर्भवतु स एवैतत्त्वतः सकते स्रष्टा कर्मकर्मवतिः एतेनैवायमन्त्रेण तदेव सर्वेदायभ्यो महीयते ब्राह्मणः शरणपुत्रभोत्रेण दीर्घवायुर्वाप्नुयात् जायुषेण भूतिः भूतिरेव स्वयं भवति भूतो भावयति ॐ भगवान् वासुदेवो भगवान् सङ्कर्षणो भगवान् प्रद्युम्नो भगवान् अनिरुद्धो भगवान् एष भगवान् एष वासुदेवः एषा सा बराबर गोपी गोपी